ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 13 श्लोका 10। मुनीन्द्रैः इत्यादि मुनीन्द्रैः इत्यादि मुनीन्द्रैरित्यादि मुनीन्द्रैरित्यादि स्तवनमुखरैः मोदितमनाः मोदितमनाः स्तवनमुखरैर्मोदितमनाः स्तवनमुखरैर्मोदितमनाः मुनीन्द्रैरित्यादि मुनीन्द्रैरित्यादि स्तवनमुखरैर्मोदितमनाः स्तवनमुखरैर्मोदितमनाः मुनीन्द्रैरित्यादि स्तवनमुखरैर्मोदितमनाः मुनीन्द्रैरित्यादि स्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् विमलतरकीर्त्या च विलसन् महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः स्वधिष्ण्यं सम्प्राप्तः सुखरसविहारी मधुरिपो सुखरसविहारी मधुरिपो स्वधिष्ण्यं सम्प्राप्तः सुखरसविहारी मधुरिपो स्वधिष्ण्यं सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते निरुन्ध्यारोगां मे सकलमपि वातालयपते निरुन्ध्यारोगं मे सकलमपि वातालयपते स्वधिष्ण्यं सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते स्वधिष्ण्यं सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते मुनीन्द्रैरित्यादि स्तवनमुखैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् मुनीन्द्रैरित्यादि स्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते स्वधिष्ण्यं सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते मुनीन्द्रैरित्यादि स्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते मुनीन्द्रैरित्यादि स्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते मुनीन्द्रैरित्यादि
स्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते मुनीन्द्रैरित्यादि स्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते